श्रीमद्भागवतं नान्गावद् स्कन्धं मुदल् अध्यायम्। अथ प्रथमोऽध्यायः। मैत्रेय उवाच। मनोस्तु शतरूपायां तिस्रकन्याश जज्ञिरे। आकुतिर्देवहूतिश्च प्रसूतिरिति विश्रुताः। आकूतिं रुचये प्रादात् अभिभ्रातृमतीं नृपः। पुत्रिका धर्ममाश्रित्य शतरूपानुमोदितः। प्रजापतिः स भगवान् रुचिस्तस्यामजिजनत्। मिथुनं ब्रह्मवर्चस्वी परमेण चमाधिना। यस्तयो पुरुषः साक्षात् विष्णुर्यज्ञस्वरूपधृक्। या श्री सा दक्षिणा भूतेरंश भूतानपायिनी। आनिन्ये स्वगृहं पुत्र्या पुत्रं विततरोषिषम्। स्वायम्भुवो मुदा युक्तो रुचिजग्राह दक्षिणाम्। तां कामयानां भगवान् उवाह यजुषां पतिः। तुष्टायां तोषमापन्नो जनयद्वादशात्मजान्। तोषप्रतोष सन्तोषो भद्रशान्तिरिडष्पतिः। यद्मः कविर्विभुत्स्वप्न सुदेवो रोचनोद्विषट्। तुषितानाम ते देवा आसन् स्वायम्भुवान्तरे। मरीचिमिश्रा ऋषयो यज्ञः सुरगणेश्वरः। प्रियव्रतोत्तानपादो मनुपुत्रो महौजसो। तत्पुत्रपौत्रनप्तॄणा मनुवृत्तं तदन्तरम्। देवहूतिमधात्तात कर्दमायात्मजां मनुः। तत्सम्बन्धि श्रुतप्रायं भवता गदतो मम। दक्षाय ब्रह्मपुत्राय प्रसूतिं भगवान् मनुः। प्रायच्छत्यकृतसर्गस्त्रीलोक्यां विततो महान्। या गर्धमसुधा प्रोक्ता नवब्रह्मर्षिपत्नयः। तासां प्रसूतिप्रसवं प्रोच्यमानं निबोध मे। पत्नीमरीचेस्तु कला शुशुवे कर्धमात्मजा। अश्यपं पूर्णिमानं च ययोरपूरितं जगत्। पूर्णिमासोत विरजं विश्वगं च परन्तप। देवकुल्यं हरे पादः शौचात्याभूत्सरिद्दिवः। अत्रे पत्न्यनुसूया त्रिजन्ये सुयशसुतान्। दत्तं दुर्वाससं सोममात्मेश ब्रह्मसम्भवान्। विदुर उवाच। आत्रे गृहे सुरश्रेष्ठा स्थित्युत्पत्यन्तहेतवः। किञ्चित् चिकित्सवो जाता एतदाख्याहि मे गुरो। मैत्रेय उवाच। ब्रह्मणा नोदितसृष्टा वत्रे ब्रह्मविताम्बरः। पत्न्या यया वृक्षं कुलाद्रिं तपसि स्थितः। तस्मिन् प्रसूनस्तबकपलाशाशोककानने। वाद्भिश्रवद्भिरुद्गुष्टे निर्विन्ध्याया समन्ततः। प्राणायामेन संयय्य मनोवर्षशतं मुनिः। अतिष्ठदेगपादेन निर्द्वन्द्वो निलभोजनः। शरणं प्रपद्येऽहं य एव जगदीश्वरः। प्रजामात्मसमं मह्यं प्रयच्छत्विति चिन्तयन्।
तप्यमानं त्रिभुवनं प्राणायामैदशाग्निना निर्गतेन मुनिर्मूर्ध्नः समीक्ष्य प्रभवस्त्रयः अप्सरो मुनिगन्धर्व सिद्धविद्याधरोरकैः वितायमान यशसस्तदाश्रमपदं ययुः तत्प्रादुर्भावसंयोग विद्योतितमना मुनिः उत्तिष्ठन्नेकपादेन ददर्श विबुदर्शभान् प्रणम्य दण्डवत् भूमावुपतस्तेर्हनाञ्जलिः वृषहंस सुपर्णस्तान् स्वैः स्वशैचिह्नैनश्य चिह्नितान् कृपावलोकेन हसद्व तेन नोपलम्बितान् तद्रोषिषा प्रतिहते निमील्य मुनिरक्षिणी चेतस्तत्प्रवणं युञ्जन्नस्तावेत् संहताञ्जलिः श्लक्ष्णया शुक्तया वाचा सर्वलोकगरीयसः अत्रिरुवाच विश्वोद्भवस्थितिलयेषु विभज्यमानैर्मायागुणैरनुयुगं विगृहीतदेहाः ते ब्रह्मविष्णु गिरिशा प्रणतोऽस्म्यहं वस्तेभ्यक एव भवतां मयिहो बहुतः एको मयेह भगवान् विबुधप्रधान क्षितिकृतप्रजननाय कथं नु यूयम् अत्रागतास्तनुभृतां मनसोऽपि दूराद् ब्रूतप्रसीदत महानिग विस्मयो मे मैत्रेय उवाच इति तस्य वच श्रुत्वा त्रयस्ते विबुधर्षभाः प्रत्यागुश्लक्ष्णया वाचा प्रहस्य तं ऋषिं प्रभो देवावुचुः यथा कृतस्ते सङ्कल्पो भाव्यं तेनैव नान्यथा सत्सङ्कल्पस्य ते ब्रह्मन् यद्वैध्यायति ते वयम् अतास्मद्धं स भूतास्ते आत्मजालोकविश्रुताः भवितारोऽङ्गभद्रं ते विस्रप्स्यन्ति च ते यशः एवं कामवरं दत्त्वा प्रतिजग्मुः सुरेश्वराः सभाजितास्तयो सम्यक्तं पथ्योर्मिषतोस्ततः सोमो भूद्ब्रह्मणोंशेन दत्तो विष्णोस्तु योगवित् दुर्वासा शङ्करस्यांशो निबोधाङ्गिरसप्रजाः श्रद्धा त्वङ्गिरसपत्नी चतस्रो सूतकन्यकाः सिनीवाली कुहुराका चतुर्थ्यनुमतिस्तथा तत्पुत्रावपरा वास्तां ख्यातो स्वरोचिषेन्तरे उतत्यो भगवान् साक्षाद् ब्रह्मिष्ठस्य बृहस्पतिः पुलस्त्यो जनयत् पत्न्याम् अगस्त्यं च हविर्भुवि सोऽन्यजन्मनि दक्राग्निर्विश्रवाश महातपाः तस्य यक्षपतिर्देव कुबेरस्ति विडासुतः रावणकुम्भकर्णश्च तथान्यस्यां विभीषणः पुलहस्य गतिर्भार्या त्रिनसूतः सतीसुतान् कर्मश्रेष्ठं वरीयांसं सहिष्णुं च महामते क्रतोरपि क्रिया भार्या वालखिल्यानसूयत
ऋषीन् षष्टिसहस्राणि ज्वलतो ब्रह्मतेजसा ऊर्जायां जज्ञिरे पुत्रा वसिष्ठस्य परन्तप चित्रकेतुप्रधानास्ते सप्तब्रह्मर्षयो मलाः चित्रकेतुसुरोषिश्च विरजामित्र एव च उल्बणो वसुबृद्ध्यानो द्युमान् शक्त्यादयो परे चित्तिस्त्वधर्वणपत्नी लेभे पुत्रं धृतव्रतम् तद्यज्ञमश्वशिरसं भृगोर्वंशं निबोध मे भृगुख्यात्यां महाभागपत्न्यां पुत्रान् जीजनत् दातारं च विधातारं श्रियं च भगवत्पराम् आयतिं नियतिं चैव सुते मेरुस्तयोरधात् ताभ्यां तयोरभवतां मृगण्डप्राण एव च मार्कण्डेयो मृगण्डस्य प्राणाद्वेदशिरामुनिः कविशभार्गवो यस्य भगवानुशनासुतः त एते मुनयः क्षत्तर्लोकान् सर्गैरभावयन् एष गर्धमदोहित्रसन्तानः कथितस्तव शृण्वत श्रद्धदानस्य सद्यः पापहरः प्रसूतिं मानवीं दक्ष उपयेमे ह्यजात्मजः तस्यां ससर्ज दुहितृः षोडशामलोचनाः त्रयोदशाद्धर्माय तथैकामग्नये विभुः पितृभ्य एकां युक्तेभ्यो भवायैकां भवच्छिते श्रद्धा मैत्री दया शान्तिस्तुष्टिः पुष्टिः क्रियोन्नतिः बुद्धिर्मेधा तितिक्षा क्रियमूर्तिर्धर्मस्य पत्न्यः श्रद्धासूतशुभं मैत्री प्रसादामभयं दया शान्तिः सुखं मुदं तुष्टिः स्मयं पुष्टिरशूयत योगं क्रियोन्नतिर्दर्पमर्थं बुद्धिरसूयतः मेधा स्मृतिं तितिक्षा तु क्षेमं कृप्रश्रयं सुतम् मूर्ति सर्वगुणोत्पत्तिर्नरनारायणावृषि ययो जन्मन्यदो विश्वम् अभ्यनन्दत्सु निवृतम् मनांसि ककुभो वाता प्रसेदु सरितोत्रयः दिव्यवाद्यन्ततूर्याणि पेतुः कुसुमवृष्टयः मुनयस्तुष्टुवुस्तुष्टा जगुर्गन्धर्वकिन्नराः नृत्यन्ति स्म स्त्रियो देव्य आसीत् परममङ्गलम् एवा प्रह्मादयः सर्वे उपतष्टुरभीष्टवैः देवावूचुः यो मायया विरचितं निजयात्मनेदं केरूपभेदमिव तत्प्रतिक्षक्षणाय एतेन धर्मसदने ऋषिमूर्धिनाद्य प्रादुश्चकार पुरुषाय नमः परस्मै सोऽयं स्थितिव्यतिकरोपशमाय सृष्टान् सत्त्वेन न सुरगणान् अनुमेय तत्त्वः दृश्यादतभ्रकरुणेन विलोकनेन यश्रीनिकेतममलं क्षिपतारविन्दम् एवं सुरगणैस्तात भगवन्तावभिष्टुतो लब्धावलोकैर्ययतुरर्चितो गन्धमादनम् ताविमौ वै भगवतो हरेरंशा विहागतो
भारव्याय च भुवः कृष्णो यदुगुरुद्भवः स्वाहाभिमानिनः शाक्नेरात्मजां स्त्रीर्न जीजनन् पावकं पवमानं च शुचिं च हुतभोजनम् तेभ्याग्नयः समभवन् चत्वारिंशत् च पञ्च च त एवैकोनपञ्चाशत् साकं पितृपितामहैः वैतानिके कर्मणि यन्नाम् अभिर्ब्रह्मवादिभिः आग्नेय इष्टयो यज्ञे निरूप्यन्तेऽग्नयस्तु ते अग्निष्वाता बर्हिषद सौम्या पितर आज्ञपाः साग्नयो नग्नयस्तेषां पत्नी दाक्षायणी स्वधा देभ्यो दधार कन्ये द्वे वयुनां धारिणीं स्वधा उभे ते ब्रह्मवादिन्यो ज्ञानविज्ञानपारगे भवस्य पत्नी तु सदी भवं देवमनुव्रता आत्मन सदृशं पुत्रं न लेभे गुणशीलतः पितर्य प्रतिरूपे स्वे भवाय नागसेरुषा अप्रौढैवात्मनात्मानम् अजहाद्योगसंयुता इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे विदुरमैत्रेयसंवादे प्रथमोऽध्यायः। श्रीहर्ये नमः। श्रीहर्ये नमः। श्रीहर्ये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय।